येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एकनिमेषः। एवं वयम् अन्तिमवर्गे वयं कियत्पर्यन्तं पठितवन्तः? बहवचोन्तोदात्ताठ्ठञ्। अग्रिमं सूत्रं किमस्ति? एकनिमेषः। बहुवचोऽन्तात् इति तावत्पर्यन्तं वयं पठितवन्तः। तदनन्तरम् अग्रिमं सूत्रमस्ति क्रतुयज्ञेभ्यश्च इति सूत्रं। क्रतुयज्ञेभ्यः च इति अग्रिमं सूत्रम्। इदमेव सूत्रं बहवचोन्तोदात्ताठ्ठञ्। तद् करणीयं वा? तद् कृतं वा? एवम्। एकनिमेषः। अद्य एतद् किं संस्कृतदिवसः अस्ति इति कृत्वा भिन्नभिन्नदूरवाण्यः आगच्छन्तः सन्ति। भवतां सर्वेषामपि संस्कृतदिवसस्य नैकाः शुभकामनाः। सर्वेभ्यः वस्तुतः प्रातःकाले एव मम सन्देशः तु प्रेषितः अस्ति। सर्वे तत् प्राप्तवन्तः अपि। अस्तु। बहुवचो मम तु संस्कृतदिनमिति बहु महत्त्वं किमपि नास्ति। मम आवर्षं प्रतिदिनं संस्कृतदिनमेव अस्ति। संस्कृतमिति वस्तुतः मम उन्मादः। तत्र तु मम एकदिवसे संस्कृतस्य बहु कोलाहलः किमपि तथा नास्ति। आजीवनं संस्कृतदिनम्। आजीवनम् एक जन्म एव संस्कृतजन्म इति करणीयम् अस्माभिः। तदेव जीवने बहुवचो अन्तोदात्ताद् ठञ् इति अग्रिमं सूत्रम्। बहुवचो अन्तोदात्ताद् ठञ् तद् तस्यैव एतत् अहं ह्यः उक्तवान् भो षत्वणत्वविषये। तत्र एवमस्ति खलु किमस्ति तत्र षत्वणत्वयोः विधायकं शास्त्रं षत्वणत्वम् इति। अस्तु अहं पुनरपि एकवारं वदामि। स्मरामि एतदहम् उक्तवान् इति ह्यः। बहुवचः अन्तोदात्ताद् ठञ् इति त्रिपदं सूत्रं। बहुवचः अन्तोदात्ताद् ठञ् इति त्रिपदं सूत्रं। तस्य व्याख्यानम् इति च व्याख्यातव्यनाम्नः इति पूर्वं यदस्ति तद् अत्रापि अनुवर्तते। तस्य व्याख्यानम् इति च व्याख्यातव्यनाम्नः इति अत्र तस्य अनुवर्तिः। तदनन्तरं पुनः तत्र भवः शेषे तद्धिताः इत्यादि यत्किमपि अस्ति तत्सर्वं पुनरपि तत्र भवति। तदनन्तरं पुनः तत्र किं वदति इति बहुवचः अन्तोदात्तात्। बहुवचः इति अर्थात् बहुवच् शब्दः अर्थात् द्वि अपेक्षया अधिक अचः स्वराः भवन्ति। तादृश बहुवच् अथवा अनेकाच्
अनेकाच्चिति अहं बुद्ध्या न उक्तवान् अनेकाच्चिति बहुवच्चिति द्वि उपरि त्रि अनन्तरं त्रि प्लस् तर्हि अनेकाच्युक्त अन्तोदात्त व्याख्यातव्यनाम प्रातिपदिकेभ्यः किं भवति ठञ् प्रत्ययः भवति इत्यर्थः तत्र ठञ् प्रत्ययः भवति इत्याशयः तत्र ठञ् प्रत्ययः भवति तत्र एवमस्ति तस्य उदाहरणं पश्यतु तत्र अन्तोदात्तमस्ति अनेकाच् अस्ति व्याख्यातव्य इति विषयः अस्ति तर्हि तत्सर्वमस्ति षत्वणत्वम् इति अस्ति षत्वणत्वम् षत्वणत्वम् इति अस्ति षत्वणत्वम् इति किमस्ति तत्र षत्वनत्वयोः विधायकं शास्त्रम् इत्यर्थे षत्वनत्वयोः विधायकं शास्त्रम् इत्यर्थे षत्वणत्वम् इति शब्दः तर्हि षत्वणत्वम् इति शब्दात् कथं भवति षत्वणत्वस्य व्याख्यानः तस्य व्याख्यानः तत्र भवः वा इति शात्वनत्विकः इति अर्थात् तत्र तस्य व्याख्यानः तत्र भवः वा इत्यर्थे शात्वनत्विकः इति रूपं भवति तत्र ठञ् प्रत्ययः भवति मूलशब्दः षत्वणत्वम् इति मूलः शब्दः षत्वणत्व इति शब्दात् किं तस्य व्याख्यानः अथवा तत्र भवः इत्यर्थे षत्वणत्व शब्दात् किं भवति ठञ् प्रत्ययः भवति ठञ् प्रत्ययः भवति चेत् नकारयुक्त आदिवृद्धि शात्वणत्व तदनन्तरं पुनः किं भवति शात्वणत्व इति भवति आदिवृद्धिः भवति शात्वणत्व इति भवति अनन्तरं शात्वणत्व इक ठ इत्यस्य इक शात्वणत्व इक यस्य इति च इति अकारलोपः शात्वनत्विकः इति रूपं भवति शात्वनत्विकः इति रूपं सुप्रत्ययरुक्ते विसर्गे शात्वनत्विकः इति रूपं भवति इति तदस्ति तदनन्तरं पुनः अग्रे गच्छामः एतत् स्पष्टमभवत् खलु अर्थात् तत्र लक्षणं निमित्तं किमस्ति बहुवच् भवतु अन्तोदात्तशब्दः भवतु तस्य व्याख्यानः इति तस्य व्याख्यानः अथवा व्याख्यातव्य इत्यर्थे तथा भवति इति उक्तम् क्रतुयज्ञेभ्यः इति क्रतुयज्ञेभ्यश्च क्रतुयज्ञेभ्यः च क्रतुयज्ञेभ्यः च इति द्विपदं सूत्रम् क्रतुयज्ञेभ्यः च इति द्विपदं सूत्रम् तत्र किमस्ति क्रतु अनन्तरं यज्ञ इति शब्दद्वयं तत्र दत्तं क्रतुयज्ञेभ्यः च इति तत्र वस्तुतः एतत् सर्वं यागवाचकशब्दाः एते यागवाचकशब्दाः क्रतु अनन्तरं यज्ञ इत्यादिकं तत्र किं भवति सोमयागेषु प्रसिद्धमस्ति एतत् तत्र एते शब्दाः सोमलताद्रव्यकयागेषु क्रतुशब्दः यज्ञशब्दश्च प्रसिद्ध इत्यर्थः मनोरमायां पश्यतु मनोरमायाम् अस्ति सोमेति सोमलताद्रव्यकयागेषु अर्थात् यत्र सोमलताद्रव्यकयागं नाम सोमयागेषु तत्र क्रतुशब्दः यज्ञशब्दश्च प्रसिद्ध इत्यर्थः तत्र बहु प्रसिद्धः भवति तर्हि अन्यतरग्रहणं व्यर्थं तत्र एका आशंका अस्ति एतद्द्वयमपि समानार्थे भवति क्रतु इति शब्दः अनन्तरं यज्ञ इति शब्दः च समानार्थे भवति तत्र अधिकभेदः नास्ति समानार्थः अस्ति तर्हि अन्यतरग्रहणं व्यर्थं तर्हि एकशब्देन कार्ये सिद्धे सति तत्र पुनः शब्दद्वयस्य प्रयोगः किमर्थम् इति प्रश्नः अर्थात् क्रतु इति वदति चेत् स एव अर्थः यज्ञ इत्यस्यापि अस्ति तर्हि तर्हि द्वयोः शब्दयोः प्रयोगस्य आवश्यकता का अस्ति कृत अर्थ इति वदति चेदपि चलति तर्हि अन्यतरग्रहणं व्यर्थम् इति उक्तं तर्हि एवं द्वयोः ग्रहणं व्यर्थं बहुवचनेन स्वरूपग्रहणनिवर्तेरित्यतः आह अर्थात् तत्र बहुवचनं ददाति बहुवचनप्रयोगं करोति चेत् तत्र तस्य किं भवति स्वरूपग्रहणनिवर्तेः पुनः स्वरूपग्रहणं तु न भवति तदर्थक अन्य शब्दानामपि तत्र ग्रहणं भवति
स्वरूपम् अर्थ अपि यदा बहुवचन शब्दं यदि ददाति बहुवचन शब्दग्रहणेन तथा नियमः अस्ति सूत्रेषु किमस्ति तत्र पुनः स्वरूपग्रहणं न भवति अर्थग्रहणं भवति तर्हि अत्र बहुवचनेन स्वरूपग्रहणनिवृत्तेः अर्थात् स्वरूपग्रहणनिवृत्तिं कर्तुं किं करणीयं सूत्रे बहुवचनस्य प्रयोगः करणीयः यदा तत्र किमस्ति तत्र सूत्रं किमस्ति क्रतुयज्ञेभ्यः तत्र उक्तमस्ति क्रतुयज्ञेभ्यः इति यज्ञेभ्यः इति वदति चेदपि पर्याप्तं यज्ञेभ्यः इति वदति चेदपि यज्ञशब्दः इत्येव अर्थः न भवति तस्य अन्ये अर्थाः अपि भवन्ति अन्ये अर्थात् अन्य समानार्थकशब्दानामपि प्रयोगः तत्र भवति तर्हि तत्र चिन्ता नासीत् परन्तु तन्न कृत्वा आचार्यः तत्र समानार्थकशब्दद्वयोः ग्रहणं तत्र कृतवान् तर्हि तस्य कः आशयः इति चेत् तस्य उत्तरं वदति किं तत्र पश्यतु सोमसाध्येषु यागेषु एतौ प्रसिद्धौ सोमसाध्येषु यागेषु एतौ प्रसिद्धौ तत्र तत्र अन्यतर उपादानेन सिद्धे तत्र अन्यतर उपादानेन सिद्धे उभयोरुपादान सामर्थ्यात् असोमकाः अपि इह गृह्यन्ते अर्थात् एतौ द्वौ शब्दौ सोमयाग प्रसिद्धौ परन्तु द्वयोः शब्दयोः अत्र उपादान सामर्थ्यात् अत्र द्वयोः शब्दयोः अपि प्रयोगेण किमस्ति तत्र क्षम्यतां मम गृहे विद्युत् प्रवाहः खण्डितः इदानीम् आगतम् रैट् तर्हि तत्र अन्यतरपद उपादानेन सिद्धे उभयपदोरुपादानसामर्थ्यात् असोमकाः अपि इह गृह्यते इति उक्तम् अर्थात् तत्र किमस्ति द्वयोः शब्दयोः ग्रहणेन किं ज्ञातव्यम् असोमकाः अपि इह गृह्यन्ते अर्थात् सोमयागसम्बन्धी तत्र यागाः न यागवाचकशब्दानां प्रयोगे अपि किं भवति अत्र अयं नियमः तत्रापि भवति इत्यर्थः नियमः कः अस्ति ठञ् प्रत्ययविधानं भवति नियमः विधेयांशः तु ठञ् एव अस्ति अत्रापि विधेयांशः ठञ् अस्ति विषयः अपि स एव तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः तत्र भवः शेषे इत्यादि विषयाः अत्रापि भवति तर्हि ठञ् प्रत्ययः भवति अत्र ठञ् प्रत्ययः भवति तर्हि अग्निष्टोमस्य व्याख्यानः तत्र भवः इत्यर्थे आग्निष्टोमिकः इति शब्दः अग्निष्टोमस्य व्याख्यानः अग्निष्टोमो नाम यागः अग्निष्टोमस्य व्याख्यानः तत्र भवः वा इत्यर्थे आग्निष्टोमिकः इति शब्दः आग्निष्टोमिकः तत्र अग्निष्टोम शब्दः अग्निष्टोम शब्दात् किं भवति अग्निष्टोम शब्दात् एतद् ठञ् प्रत्ययः अन्य सर्वं समानं तत्र आदिवृद्धि इक आदेशः यस्य इति च इति अकारलोपः अग्निष्टोम इक अग्निष्टोमिक इति रूपं भवति वाजपेयिकः इति अपरः शब्दः एते सर्वे यागवाचकाः तत्र वाजपेयिकः इति अर्थात् कस्मिन् अर्थे भवति वाजपेयग्रन्थम् अधिकृत्य वाजपेयग्रन्थस्य व्याख्यानं तत्र भवः इत्यर्थे वाजपेयस्य व्याख्यानः अथवा तत्र भवः इत्यर्थे
वाचपेय शब्दात् किं भवति ठञ् प्रत्ययः भवति ठञ् प्रत्ययः भवति चेत् इक आदेशः भवति पूर्ववत् यथा पूर्वं तद् भवति वाचपेय आदिवृद्धिविषयः नास्ति तत्र वाचपेय अनन्तरं ठस्य इकादेशः वाचपेय इक वाचपेयिक इति रूपं भवति पाकयज्ञिकः इति अग्रिमं रूपम् पाकयज्ञिकः राजसूयिकः पाकयज्ञिकः नावयज्ञिकः इति एते सर्वे यागवाचकशब्दाः सर्वेषां प्रक्रिया तु वक्तव्या नास्ति पाकयज्ञिकः इति तत्र पाकयज्ञस्य व्याख्यानः तत्र भवः इत्यर्थे पाकयज्ञिकः राजसूयस्य व्याख्यानः अथवा तत्र भवः इत्यर्थे राजसूयिकः पुनः किमस्ति एकमस्ति नावयज्ञिकः नवयज्ञमिति भवति नवयज्ञं नाम तस्य आग्रायणेष्टि इत्युच्यते आग्रायणेष्टि तस्यैव वस्तुतः नावयज्ञिकः इति नवयज्ञं नाम आग्रायणेष्टि इत्युच्यते पाकयज्ञः नाम वैश्वदेवता इति वैश्वदेवो देवता भवति तस्य वैश्वदेव देवतामुद्दिश्य यः यागः भवति सः तु किं भवति तस्य नाम अस्ति पाकयज्ञिकः इति पाकयज्ञः इति तर्हि पुनः किम् उक्तं बहुवचनं स्वरूपविधिनिरासार्थम् इति अत्र सूत्रे स्वरूपविधानं किं स्वरूपविधानं क्रतुयज्ञेभ्यः इति बहुवचनं तत्र शब्दद्वयमेव अस्ति तथापि तत्र बहुवचनप्रयोगः अस्ति क्रतु अनन्तरं यज्ञ इति क्रतुयज्ञाभ्याम् इति कर्तुं शक्यमासीत् कारणं तत्र शब्दद्वयमेव अस्ति खलु सूत्रे क्रतु अनन्तरं यज्ञ इति शब्दद्वयं तर्हि द्विवचनं भवति परन्तु अत्र आचार्यः बहुवचनं कृतवान् तत्र बहुवचनप्रयोगेण एतत् ज्ञातव्यमस्ति तत्र तस्य आशयः नाम तत्र स्वरूपविधि निरासार्थं तत्र स्वरूपविधि नास्ति अर्थग्रहणं करणीयम् एतेषाम् अर्थात् एतादृश यागवाचकार्थानां यागार्थवाचकानां शब्दानां प्रयोगे इति तत्र अर्थग्रहणं करणीयं तत्र स्वरूपग्रहणं विषयः नास्ति इति तदर्थं सः शब्दः तत्र दत्तः अस्ति अन्यत् किमस्ति अनन्त उदात्तार्थम् आरम्भः इति अस्ति तत्र किमस्ति इत्युक्ते तत्र पूर्वसूत्रेण किमस्ति अन्तोदात्तशब्दानामेव किमासीत् अन्तोदात्तशब्दानां तत्र ठञ् प्रत्ययः उक्तः आसीत् तर्हि अनेन सूत्रेण किं भवति अनन्तोदात्तार्थम् आरम्भः इति अर्थात् यत्र अन्तोदात्तत्वं नास्ति तत्र न अन्तोदात्तम् अनन्तोदात्तम् अन्य अनन्तोदात्तं अनन्त उदात्तं नास्ति न अन्तोदात्तम् अनन्तोदात्तम् इति तत्र तस्य विग्रहः करणीयः अन्यथा अनन्त उदात्त इति नास्ति न अन्तः न अन्त अनन्त इति अनन्तोदात्त न अन्तोदात्त अनन्तोदात्त इति करणीयम् इति आरम्भः इति उक्तं तत्र सूत्रस्य तेन कारणेन सूत्रस्य आरम्भः कृतः इति तस्य आशयः तर्हि पुनः अग्रिमं सूत्रमस्ति अध्यायेष्वेव ऋषेः इति अध्यायेष्वेव ऋषेः इति अध्यायेष्वेव ऋषेः इति अध्यायेष्वेव ऋषेः इति तत्र द्विपदं सूत्रं किं किमस्ति अध्यायेषु एव ऋषेः इति त्रिपदं सूत्रम् अध्यायेषु एव
ऋषेः इति अध्यायेष्वेव ऋषेः इति अध्यायेषु ठस्य ठञ् इति अनुवर्तते ठञ् प्रत्ययविधायकं सूत्रं ठञ् इति अनुवर्तते तस्य व्याख्यान इति च व्याख्यातनाम्नः इति तत्सूत्रम् अत्रापि अनुवर्तते तस्य व्याख्यानः इति च व्याख्यातव्यनाम्नः इति अत्र अनुवर्तते अनन्तरं पुनः तत्र भवः इत्यपि अस्ति शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वं तत्र यथा पूर्वं भवति तत्र सूत्रार्थः एवमस्ति ऋषिशब्देभ्यः लक्षणया व्याख्येयग्रन्थवृत्तिभ्यः भवे व्याख्याने च अध्याये ठञ् स्यात् इति उक्तम् अध्याये ठञ् स्यात् तत्र किमस्ति तत्र षष्ठी सप्तमी विषयः अस्ति व्याख्यातव्यनाम ऋषिवाची ऋषिवाची प्रातिपदिकं भवति ऋषिवाची प्रातिपदिकः ततः भवार्थे अथवा व्याख्यानार्थे अध्याये गम्यमाने यत्र अध्यायः एकैक अध्यायः भवति खलु एकैकस्मिन् ग्रन्थे यत्र अध्याये गम्यमाने तत्र अध्यायः नाम क्वचित् ग्रन्थविशेषः अयम् इति अस्ति अध्यायो नाम ग्रन्थविशेषः अर्थात् तत्र एक ग्रन्थः एकस्मिन् ग्रन्थे एकः अध्यायः वेदविषयकमस्ति सर्वं तत्र आचार्यः तत्र स्याद् वसिष्ठः तर्हि तत्र वासिष्ठिकः अध्यायः इति उच्यते तस्य अध्यायः इति उच्यते तत्र अध्यायेषु इति तत्र विशेषार्थे अयं नियमः तर्हि तत्र पुनरपि एकवारं पश्यतु ऋषिशब्देभ्यः लक्षणया अस्ति तद् अर्थात् ऋषि वस्तुतः ग्रन्थः नास्ति तद् लक्षणया तेन कृतम् इति ग्रन्थः इत्यर्थे वसिष्ठेन दृष्टो मन्त्रः वासिष्ठः तस्य व्याख्यानः तत्र भवः वा वासिष्ठिको अध्यायः इति तत्र प्रयोगः भवति सूत्रार्थः तत्र उक्तः अस्ति सूत्रार्थः कथं भविष्यति ऋषिशब्देभ्यः लक्षणया अनन्तरं व्याख्येयग्रन्थवृत्तिभ्यः अत्र व्याख्येयग्रन्थवृत्ति भवति तत्र यस्य विषये तत्र विवरणं करणीयं तद्भ्यः भवे अथवा व्याख्याने च अध्याये अर्थात् यस्य अध्यायस्य व्याख्यानं करणीयम् अथवा यस्मिन् अध्याये भवति इति भवे व्याख्याने च अध्याये तत्र किं भवति ठञ् प्रत्ययः भवति इत्यर्थः तर्हि तस्मिन् अर्थे अण्प्रत्ययः भवति तर्हि पश्यतु तत्र वसिष्ठेन दृष्टः मन्त्रः वासिष्ठः इति अभवत् वसिष्ठेन दृष्टः मन्त्रः वासिष्ठः तस्य व्याख्यानः इत्यर्थे अथवा तत्र भवः इत्यर्थे वा वासिष्ठिको अध्यायः इति तस्य व्याख्यानः तत्र भवो वा वासिष्ठिको अध्यायः इति कथं भवति वसिष्ठ इति यदि प्रातिपदिकं भवति वसिष्ठ इति प्रातिपदिकात् किं भवति वसिष्ठ इति प्रातिपदिकात् वसिष्ठ ततः स्पष्टमस्ति तत्र किमपि न करणीयं ठञ् प्रत्ययः आदिवृद्धि इक आदेशः वासिष्ठिकः इति रूपं भवति तत्र वासिष्ठिकः अध्यायः इत्यर्थः वासिष्ठिकः अध्यायः यत्र अध्यायार्थः भवति तत्रैव अयं प्रयोगः भवति अन्यत्र तु न भवति अन्यत्र तु यत्र अध्यायेषु किम् इति तत्र यत्र अध्यायार्थः नास्ति तत्र तु अयं विषयः नास्ति तत्रैव अध्यायेषु किमिति वासिष्ठी ऋक् इति उक्तं वासिष्ठी ऋक् तत्र वासिष्ठी ऋक् इत्यत्र अध्यायः इत्यर्थः नास्ति तस्य केवलम् एषः एव अर्थः भवति किं
ऋचः अध्याय समाख्याभावाद् न छञ्जिति भावः इति मनोरमा। परन्तु तस्य आशयः नाम वसिष्ठेन उपलब्धानां मन्त्राणां व्याख्या ऋच इति अर्थः। तत्र केवलं ऋक् इत्यर्थः। तत्र वासिष्ठी ऋक् इत्युक्ते केवलं किमस्ति अध्यायः इति यत्र यस्मिन् पूर्वोक्तं यस्मिन् अध्याये वसिष्ठमन्त्राणां व्याख्या अस्ति इति पूर्वोक्तम् अस्ति। अत्र तु तथा नास्ति। अत्र केवलम् एकमन्त्रः तस्य व्याख्या इत्यर्थे एकमन्त्रः वासिष्ठी ऋक् इति। तेन किं भवति तत्र अध्यायार्थः नास्ति। अध्यायार्थः नास्ति इति कृत्वा तत्र ठञ् प्रत्ययः न भवति इत्यर्थः। पौरोडाश पुरोडाशात् पौरोडाश पुरोडाशाष्ठन् इति अग्रिमं सूत्रम्। पौरोडाश पुरोडाशाद् किं भवति ठन् पौरोडाश पुरोडाशाद् ठन् इति। तत्र किं किं भवति इति पश्यामः। पुरोडाश सहचरितः मन्त्रः पुरोडाशः। पौरोडाश शब्दः पुरोडाश शब्दः इति शब्दद्वयम्। तत्र सूत्रे किमस्ति पौरोडाश पुरोडाशाद् ठन् ठन् अस्ति। पुरोडाश ष्ठन् इति प्रत्ययः। ष्ठन् इति प्रत्ययः स्वरनिमित्तमस्ति। तत्र प्रत्ययः अस्ति ष्ठन् इति प्रत्ययः विधीयते। षकारः इति भवति। तत्र किं भवति पौरोडाश पुरोडाशादिति तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः इति सर्वं तत्र अनुवर्तते। तदनन्तरं तत्र भवः इति भवति, शेषे इति भवति, तद्धिताः इति भवन्ति, तत्सर्वे भवन्ति। एवं पुरोडाश सहचरितः तत्र किं सूत्रार्थः स्पष्टः अस्ति इति कृत्वा तत्र उक्तं नास्ति। तत्र किमस्ति पुरोडाश शब्दसहि पुरोडाश अनन्तरं पुरोडाश तस्य व्याख्यानम् अथवा तत्र भवः इत्यर्थे तत्र ष्ठन् प्रत्ययः एव भवति। तत्र किमस्ति इति पश्यामः। पौरोडाशः इत्युक्ते किमस्ति पुरोडाश सहचरितो मन्त्रः पुरोडाशः स एव पौरोडाशः। कश्चन मन्त्रविशेषः। पुरोडाशः इति एक यज्ञद्रव्यविशेषः। पुरोडाशः इति यज्ञे उपयुज्यते। यज्ञे उपयुज्यमानः हविर्विशेषः अस्ति पुरोडाशः। तद्भवन्तः मीमांसाशास्त्रेषु द्रष्टुं शक्नुवन्ति पुरोडाश शब्दः। तत्र पुरोडाशः इत्युक्ते यज्ञद्रव्यमस्ति विशिष्टं। किञ्चित् तण्डुलादिपिष्टेन निर्मीयमाणं तत् तादृशं किञ्चित् अस्ति तत् पुरोडाशः इत्युच्यते। अष्टकपाल इत्यादि तस्य निर्माणप्रक्रिया अपि अस्ति। तर्हि पुरोडाश सहचरितः मन्त्रः पुरोडाशः स एव पौरोडाशः। समानार्थकशब्दः पुरोडाश एव पौरोडाशः। अर्थात् अर्थभेदः नास्ति, केवलं शब्दभेदः अस्ति। पुरोडाश एव पौरोडाशः। ततः ष्ठन् अर्थात् पुरोडाश शब्दात् वा पौरोडाश शब्दात् तस्य व्याख्यानम् अथवा तस्य व्याख्यानः अथवा तत्र किं वदामः तस्य तत्र भवम् इत्यर्थे पौरोडाश शब्दात् पुरोडाशे भवः अथवा पौरोडाशे भवः इति प्रथमं पौरोडाश शब्दः पौरोडाश प्लस् किं ष्ठन् भवति। षकारस्य संज्ञालोपः नकारस्य संज्ञालोपः ठ अवशिष्यते। पौरोडाश इक ठस्य इकादेशः पौरोडाश इक पौरोडाश इक यस्यति चेति अकारलोपः पौरोडाश इक पौरोडाशिक सुप्रत्ययरुत्वे विसर्गे पौरोडाशिकः। एवमेव पुरोडाश शब्दात् पुरोडाशिकः इति। पुरोडाश शब्दात् पुरोडाशिकः।
छन्दसो यदणौ इति अग्रिमं सूत्रम्। छन्दसो यदणौ छन्दसो यदणौ इति सूत्रं। छन्दसः यदणौ इति तत्र यत् अणुच इति यदणौ इति तत्र छन्दस् इति शब्दः छन्दस् इति शब्दात् एवमेव अस्मिन् अर्थे सर्वं समानम् अस्ति। तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः इति तद् भवति। अनन्तरं पुनः किं भवति तत्र तत्र भवः इत्यर्थे भवति। तदा शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वं तत्र भवति। तर्हि तत्र एतत् छन्दस् इति शब्दात् यत् प्रत्ययः अपि भवति, अन्यथा अण् प्रत्ययः भवति इति प्रत्ययद्वयं भवति। छन्दसः यदणौ इति। छन्दसः यदणौ उदाहरणं छन्दस्यः छान्दसः इति उदाहरणद्वयं। छन्दस्यः इति एकः शब्दः, तस्य किमस्ति तस्य अर्थः छन्दसां व्याख्यानः अथवा तत्र भवः इत्यर्थे। छन्दसां व्याख्यानः अथवा तत्र भवः इत्यर्थे छन्दस् इति शब्दात् यत् प्रत्ययः भवति चेत् छन्दस्यः इति रूपम्, अण् प्रत्ययः भवति चेत् छान्दसः इति रूपं भवति। प्रक्रियाः तु सरलाः समानाः। अर्थात् यत् प्रत्ययः छन्दस्य यत् प्रत्ययः छन्दस्य इति भवति। यदा अण् प्रत्ययः भवति चेत् आदिवृद्धिः भवति। तत्र छान्दस छान्दस इति रूपं भवति। तत्र समानरूपमस्ति। अग्रिमं सूत्रमस्ति तत्र द्व्यच्। के शब्दाः तत्र भवन्ति इति द्व्यच् पुनः ऋत् तदेव द्व्यज्ऋत् द्विजृत् इति द्व्यजृत् इति पठितुं किञ्चित् कष्टं भवति, सम्यक् दृष्ट्वा पठनीयं भवति। तत्र द्व्यजृत् इति प्रथमम् अभवत् द्व्यच् ऋत् द्व्यजृत् ब्राह्मण ऋक् प्रथम अध्वर पुरश्चरण नामाख्यात नामन् आख्यात इति अस्ति। नामाख्यातात् किं भवति? नामाख्यातात् ठक् इति सूत्रम्। द्व्यजृ ब्राह्मण ऋक् प्रथमाध्वर पुरश्चरण नाम आख्यातात् ठक् इति सूत्रम्। द्व्यज् ब्राह्मण प्रथमाध्वर पुरश्चरण नामाख्यातात् ठक् इति सूत्रम्। तत्र के शब्दाः सन्ति? द्व्यच् ऋत् ब्राह्मण ऋक् प्रथम अध्वर पुरश्चरण नामन् आख्यात एते शब्दाः भवन्ति। एतेभ्यः इत्यर्थः। एतेभ्यः शब्देभ्यः इति के शब्दाः पुनरेकवारं वयं पश्यामः। तत्र मनोरमायाम् एते शब्दाः दत्ताः सन्ति। पश्यतु, द्व्यच् ऋत् ब्राह्मण ऋक् प्रथम अध्वर पुरश्चरण नामन् आख्यात एभ्यः इत्यर्थः। एभ्यः ठक् स्यात् इति उक्तम्। एभ्यः ठक् स्यात्, एतेभ्यः शब्देभ्यः ठक् प्रत्ययः स्यात् इत्यर्थः। तर्हि अत्रापि एवमेवं भवति। तत्र अनुवृत्तिः भवति तस्मिन्नेव अर्थे, यथा पूर्वोक्तप्रकारेण अर्थः तु समानः एव अस्ति। अत्रापि तस्य व्याख्यानः इति च व्याख्यातव्यनाम्नः इति सूत्रस्य विषयः एव अनुवर्तते। अत्र तत्र भवः इत्यपि अनुवर्तते। शेषे तद्धितः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एते सर्वे तत्र भवन्ति। तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः इति स एव विषयः। तर्हि द्व्यच्
यत्र अच्युद्वयं भवति तादृशवर्णः अच्युद्वयं भवति तादृशवर्णः भवति यत्र तादृशशब्देभ्यः इति तत्र द्व्यच् इति द्विच् द्व्यच् तत्र तत्र तस्य उदाहरणमपि अस्ति द्व्यच् इत्यस्य उदाहरणं दत्तमस्ति द्व्यच्क इत्यस्य उदाहरणम् ऐष्टिक इति शब्दः ऐष्टिक इति शब्दः द्व्यचः ऐष्टिक इति ओ तत्र एकनिमेषः भवतां किञ्चित् प्रथमम् उदाहरणं किमस्ति भवतां पुस्तके किम् उदाहरणं दत्तमस्ति शैक्षिक इति उदाहरणं दत्तमस्ति इति मन्ये शैक्षिक अस्ति खलु ऐष्टिक अस्ति वा नास्ति खलु अस्ति वा अस्तु